दिनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रोत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं दोष्टूयमानोऽप्यगुणो विभुर्विजेतेतराम्। शक्यं पूर्वस्मिन् अवधौ कतिचन विषयाः अस्माभिः ज्ञाताः आसन्। तत्र रुदविदमुषग्रहिः स्वपि प्रच्छः संश्च एतेभ्यः धातोः परः यः सन् अस्ति सन्प्रत्ययस्य कित्वं विकल्पेन भवति इति उक्तं। कित्वं भवति इति उक्तं। तत्र पठितानां धातूनां सन्नन्तरूपाणि ज्ञातानि। ततः परं सनिग्रहगुहोश्च इत्यस्य ग्रहधातोर्विषयेऽपि अस्माभिः ज्ञातमस्ति। जिघृक्षति इति रूपं तत्प्रसङ्गात् स्वपधातुरपि तत्र अस्ति सम्प्रसारणयोग्यः इति कृत्वा सुषुप्सति इति रूपमपि साधितं। ततः किरश्च पञ्चभ्यः इति सूत्रं पठितं। तत्र विद्यमानानामपि धातूनां सन्नन्तरूपाणि ज्ञातानि सन्ति। मध्ये कश्चन विचारः आगतः। अत्र किरश्च पञ्चभ्यः इति पञ्च धातवः गृह्यन्ते। पञ्च इति पञ्चशब्दस्य पञ्चन् शब्दस्य पाठात् वृत्करणं आवश्यकमिति तत्त्वबोधिनीकारः कथयति। तत्र धातूनां विशिष्टकार्यं यत्र गणः विशिष्य स्वीक्रियते तद्गणे एतावन्तः धातवः अपेक्षिताः इति यत्र भवति तदा वृत्तिति वृत्करणं क्रियते। रुदादिभ्यः सारधातुकः रुदादयः कति धातवः स्वीकर्तव्याः इति चेत् रुद इत्यारभ्य केचन धातवः स्वीक्रियन्ते ततः वृत् इति धातुपाठे क्रियते। तावता रुदादिगणः समाप्तः इत्यर्थः। रुदादयः इत्यनेन रुदश्च पञ्चभ्यः तत्रापि पञ्चभ्यः इति किरश्च पञ्चभ्यः इति पञ्चभ्यः इत्यस्ति। यत्र पञ्चभ्यः इत्यस्ति तत्र धातुपाठे वृत्करणं न कर्तव्यम् इति सूच्यते अनेन। भवतु तत्र किरादिगणे बहवः शब्दाः स्युः तत्र पञ्चमं यथा ग्रहणं स्यात् तदर्थम् अत्र पञ्चग्रहणं कृतमिति वा स्यात्? महोदय स्पष्टं न श्रुतं। किरादिगणे वदन्तु। अन्यत्र गणेषु आदिग्रहणं करोति। हरि ओम्, श्रूयते? आं महोदय।
पृच्छन्तु भवदीयः प्रश्नः कः इति। अहं कथयामि किरादि इत्यत्र क्री इति आरभ्य बहूनि तत्र बहवः धातवः सन्ति। अतः तत्र ते सर्वेषां धातूनां ग्रहणं मा भूत्, केवलं पञ्चानामेव ग्रहणं भवतु इति कृत्वा तत्र पञ्चभ्य इति सूत्रे गृहीतं स्यात्। तदेव तदेव उच्यते। पञ्चभ्य इति कुतः? इदं प्रयोजनमस्ति खलु। किन्तु धातुपाठे कृ विक्षेपे दृ निकरणे इत्यादि धातून् पठित्वा अन्ते यदा दृङ् भवति, अन्तिमः धातुः पञ्चमः कः? पृच्छ इत्यस्ति खलु। तत्र एते सर्वेपि तुदादिगणीयाः धातवः। तत्र अन्तिमः यः धातुरस्ति पृच्छ धातुः, ततः परं वृत् इति क्रियते। कृ दृ दृङ् दृङ् पृच्छ वृत् इति उच्यते। वृत् इत्युक्ते किमपि विशिष्टं कार्यं निर्दिश्य वृत्करणं एतेभ्यः धातुभ्यः इति नियमः क्रियते। इदानीम् एतेषां पञ्चानां धातूनाम् अनन्तरं वृत् इति उक्तम् इत्यतः तर्हि पञ्चग्रहणं किमर्थम् इति चेत् धातुपाठे वृत्करणं नास्ति इति अनुमीयते अनेन। पञ्चभ्यः भवता यदुक्तं तदेव प्रयोजनं मया उच्यते। वृत् इत्यत्रापि इतोपि अधिकाः धातवः न स्वीकर्तव्याः इति सूचनाय एव वृत् इति करणं क्रियते। यतोहि किरादयः वृत्ताः इत्यर्थः। परन्तु इदानीं पञ्चभ्यः इति सूत्रकारेणैव गृहीतत्वात् पञ्चानामेव ग्रहणं भवति, अतिरिक्तानां ग्रहणं नास्ति इति गम्यते। पुनः धातुपाठे वृत्करणं नास्ति इति अनेन गम्यते। प्रयोजनं तु तदेव, पञ्चानामेव ग्रहणमिति। वृत्करणं कृतं वा अथवा पञ्चभ्यः इत्यस्ति खलु, पञ्चसङ्ख्या गृहीता इत्यतः वृत्करणं नास्ति इत्येव उच्यते। अग्रे गच्छामः। तत्र मध्ये दृङ्धातोः अथवा दृङ्धातोः झङ् इति चतुर्थः यः धातुरस्ति तत्र रूपं प्रदर्शितमस्ति अस्माभिः दिधरिषति इति। तत्र प्रश्नः अस्ति कथम् उद्दिधीर्षुः इति। यतोहि अनेन सूत्रेण यद्यपि अत्र कृ गृ दृङ् झङ् प्रच्छ इति पञ्चधातवः सन्ति, कृ गृ इत्यनयोः ऋकारान्तत्वात् इडागमः प्राप्त एव, किन्तु शुरुकः किति सनिग्रहगुहोश्च इत्येवम् उगन्तत्वात् सनः इडागमः निषिध्यते। तद्विषये तयोः इडागमः विधीयते किरश्च पञ्चभ्यः इत्यनेन। दृङ् धृङ् प्रच्छ एते स्वतः अनिटः, तत्र सनः इडागमविधानाय इदं सूत्रम् इति उक्तम्। इदानीं धृङ् इति कस्य ग्रहणं? तुदादौ विद्यमानस्य ग्रहणं खलु धृङ् इति। तर्हि तस्य धर्तुमिच्छति इत्यर्थे दिधरिषते इति रूपं प्रदर्शितं सनि। इत्युक्ते धृ स इत्यवस्थायां सनः इडागमः कृतः, तदा कथञ्चिदपि दिधरिषते इति रूपं भवति। अथवा सनाशंस भिक्ष उः इत्येवं यदि उप्रत्ययः क्रियते दिधरिषुः इति भवति। दिधीर्षुः इति न भवति, उद्दिधीर्षुः इति कथं तर्हि उद्दिधीर्षुः इति तत्र समाधीयते भौवादिकयोः धृङ् धृयोः इति ग्रहाण। इह तु अवश्यं किरश्च पञ्चभ्यः किरधातुमारभ्य पञ्चभ्यः धातुभ्यः परस्य सनः इडागमो भवति इति उक्तम्। एवञ्च कृ धातुः तुदादौ वर्तते, तथा आरभ्येव वक्तव्यम्। एते पञ्चापि धातवः तौदादिकाः एव, तुदादिगणीयाः एव। तस्मात् तत्र अवश्यम् इडागमः भवति। उद्दिधीर्षुः इत्यत्र भौवादिकः धृङ् धातुः सः ग्राह्यः। धृ इत्यपि धातुः धृङ् धृयोः भौवादिकयोः इति ग्रहाण इत्युक्तम्। तदा किं भवति? द्वादौ विद्यमानस्य धृ इत्यस्ति, धर्तुमिच्छति इत्यं विग्रहः, सन् प्रत्ययः धृ स इति। इदानीम् अयम् अनिट् धातुः किरश्च पञ्चभ्यः इति
सूत्रे भौवादिकस्य ग्रहणं नास्ति चौदादिकस्यैव एतत् न विस्मर्तव्यम्। अतः इडागमो नास्ति। इडागमः नास्ति चेत् तत्र अज्जनगमां सनि इत्यस्ति। अज्जनगमां सनि अजन्तानां दीर्घो अनुपदमेव सूत्रं पठिष्यते। सनि परतः अजन्तधातोः दीर्घो भवति इति। तथा धृ स इति रूपम् इति जातम्। तत्र इदानीम् इको झल् इत्यनेन अग्रे सूत्रम् आयास्यति। इको झल् इगन्तात् जलादिः सन् कित्स्यादिति किद्वद्भावः उच्यते। सनः कित्वम् उच्यते। यदा कित्वं तदा गुणो न किति चेति निषेधः। ध्रू सा इत्यस्ति। इदानीं यदा गुणो निषिध्यते तदा एकं कार्यमस्ति ऋत इद्धातोः इति। ध्रू स इत्यवस्थायां तत्र इडागमः न भवति। किरश्च पञ्चभ्यः इत्यत्र तौदादिकस्यैव धातोः ग्रहणं। भौवादिकः यः दृङ् धातुः तस्य इडागमो नास्ति। तस्मात् अज्जनगमां सनि इत्येवम् अजन्तस्य तस्य धातोः दीर्घे ध्रूस इति जाते इदानीम् इको झल् इति सूत्रेण वक्ष्यमाणेन सूत्रेण सनः किद्वद्भावे सति गुणनिषेधे सति ऋत इद्धातोः इत्येवं ऋकारस्य इकारादेशो भवति। स च ऋकारस्य स्थाने जायते इत्यतः रपरः भवति। ततश्च धिर् इति जातम्। धिर् सा। इदानीं हरिच इति सूत्रेण दीर्घः कर्तव्यः अस्ति। दीर्घे कृते धीर् इति अस्ति। धीर सा इति। इदानीं संयमोः इति द्वित्वं। द्वित्वे सति धीर धीर सा पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः इत्यादिषु कार्येषु कृतेषु अभ्यासे चर्चा इति जस्त्वञ्च क्रियते। दि धीर सा इणः परत्वात् षत्वं सनः सकारस्य दिधीर्ष इति जातम्। सनाद्यन्ता धातवः इति धातुसंज्ञायाम् इदानीं लडादयः भवन्ति। उद्दिधीर्षते इति। अत्र तु उद्दिधीर्षुः उदिति उपसर्गः ग्राह्यः। दिधीर्ष इत्यस्ति। तस्मात् इदानीं सनाशंसभृक्ष उः इति सूत्रेण उ प्रत्ययः भवति कर्तरि। तदा उद्दिधीर्षु उद्दिधीर्ष उ इत्यस्ति। उद्दिधीर्षुः तस्य आर्धधातुकसंज्ञा वर्तते इत्यतः अतो लोपः इत्येवम् अकारस्य लोपे दिधीर्षुः उदिति उपसर्गः अस्ति। उद्दिधीर्षुः इति रूपं सिद्ध्यति। एवञ्च अयं तौदादिकस्य तौदादिकः अयं धातुर्न किन्तु भौवादिकः धृङ् धातुः अथवा ध्रै धातुर्वा इति ग्रहाण इत्यस्ति। तत्र इदानीं अज्जनगमां सनीति एवम् अन्यदपि सूत्रम् इको झल् इति सूत्रं स्मृतम् अस्माभिः। तथा उदाहरणेन सह इदानीं कथयति। भवितुमिच्छति इत्यर्थे भूधातोः सन् प्रत्ययः। भवितुमिच्छति इत्यर्थे सनि भू स इत्यवस्थायां यद्यपि भूधातुः सेट् दोसत्तायाम् उदात्तः परस्मैपदी इत्युक्तम्। तस्मात् अयम् एकाच उपदेशेनुदात्तादि निषेधस्य विषयो न। इडागमः भवति सेट् धातुः। तथापि आर्धधातुकस्य सनः इडागमो न भवति। सनिग्रहगुहोश्च इति निषेधः। ग्रहेः गुहेः उगन्ताच्च धातोः परस्य सनः इण् स्यात् इत्युक्तम्। अयम् उगन्तः धातुः इति कृत्वा सनः इडागमो न भवति। भू स इत्यस्ति। इदानीम् अज्जनगमां सनि इति दीर्घः यद्यपि दीर्घ एव अस्ति तथापि अजन्तधातुः इति कृत्वा पर्जन्यन्यायेन पर्जन्यवल्लक्षणप्रवृत्तिः इत्यस्ति। तेन न्यायेन दीर्घे अस्ति भूसा इति जाते। तत्र इदानीम् इको झल् इत्येवं
किद्वद्भावः उच्यते। असंयोगात् लिट् इत्यतः कित् इति अनुवर्तते। मृड मृद उष उध उष क्लिश रुदमिद उषग्रहिः स्वपि प्रच्छः संश्च इति सूत्रात् सन् इति वर्तते। तस्मात् इगन्त इक् इत्यनेन धातुः विशेषः। तत्र झल् इति इको झल् इत्यस्ति। झल् इत्यनेन झलादिः इति दृश्यते। झल् इति सनः विशेषणम्। तत्र जलादेः सनः ग्रहणम् इको झल् इति। एकं क्षणम् आगच्छामि। इको झल् एवं तत्र इगन्तादिति विशेषणेन तदन्तविधिः सनः कित्वमुच्यते इत्यतः सन् प्रत्ययश्च धातोर्विधीयते इत्यतः सन धातुः आक्षिप्यते। येन विना यन्नोपपद्यते तत्तेन आक्षिप्यते इत्यस्ति। तस्मात् धातुं विना सनः स्थितेः असम्भवात् सना धातुराक्षिप्यते। तस्य धातोः इकः इति विशेषणम्। इगन्ता धातोः इत्यर्थः। इगन्तात् जलादिस्सन् कित् स्यात्। एवञ्च प्रकृते इडागमः निषिद्धः इत्यतः सन् जलादिः लभ्यते। तस्मात् यद्यपि तत्र एकः संशयः आयाति, जल् इत्यस्ति सन् इत्यस्ति, परन्तु जलन्तः सन् इति वक्तव्यं भवति। जल् सन् सनः यथा विशेषणं इति जलन्तः सन् इति वक्तव्यं, किन्तु जलन्तः सन् इति न सम्भवति इत्यतः तदादिविधिरेव अत्र स्वीकर्तव्यः भवति। जलादिः सन् यतोहि व्यावर्त्यं वक्तव्यं खलु। विशेषणं यदा दीयते तदा व्यावर्त्यं वक्तव्यं। जलन्तः सन् इत्युक्ते व्यावर्त्यं किमपि न भवति। तस्मात् सम्भवो नास्ति जलन्तः सन् इत्युक्ते। नकारस्य संज्ञायां लोपे सति जलन्तः सन् कदापि न भवति, नकारः अस्ति चेदपि न भवति। तस्मात् जलादिः इति विशेषणं के सनः अन्त्यविशेषणं जलन्तः इति कथने प्रयोजनं नास्ति इत्यतः तत्र तदादिविधिः स्वीक्रियते। इत्यपि तदादिविधौ यस्मिन् विधिस्तदादा वल्ग्रहणे इति वर्तते। वल्ग्रहणे यस्मिन् विधिः इत्युक्ते तस्याः परिभाषा वार्तिकस्य अर्थः अस्ति विशेषणविशेष्ययोः उभयोः सप्तम्यन्तत्वे विशेषणवाचकं वर्णवाचि चेत् वर्णवाचिविशेषणं चेत् तदा तदादिविधिः न तु तदन्तविधिः इत्यस्ति। प्रकृते वर्णवाचिविशेषणम् अस्ति, विशेषणविशेष्ययोः सप्तम्यन्तत्वं नास्ति। तस्मात् कथं तदादिविधिः तदन्तविधौ प्रयोजनं नास्ति, सम्भवो नास्ति इत्यतैव तदादिविधिः स्वीक्रियते। एवञ्च इगन्तात् धातोः परः जलादिः सन् कित् स्यात् इति सूत्रार्थः। प्रकृते भूधातुः इगन्तः धातुर्वर्तते, ततोऽग्रे सन् प्रत्ययः अस्ति, सः जलादिः इति कृत्वा तस्य किद्वद्भावः उच्यते। किद्वद्भावस्य फलं गुणाभावः, अन्यथा सार्वधातुकार्धधातुकयोः गुणः स्यात्। बुभूषति इति रूपं प्रदर्शितम्। इदानीं भूस इत्यवस्थायां संज्ञोः इति द्वित्वे भूभूसा इति जाते पूर्वोऽभ्यासः अलादिशेषः ह्रस्वः। एतेषु कार्येषु कृतेषु भू भूसा इत्यस्ति। अभ्यासे चर्चा इत्येवं जष्टं भवति। भू भूसा इणः परत्वेन सनः सकारस्य षत्वं बुभूषा। ततः सनाद्यन्ता धातवः इति धातुत्वे लडादयो भवन्ति। बुभूषति इति रूपं सिद्ध्यति। बुभूषति भवितुमिच्छति, बुभूषति, बुभूषाञ्चकार, बुभूषिता
बुभूषिष्यति, बुभूषतु, अबुभूषत्, बुभूषेत्, बुभूष्या, अबुभूषीत्, अबुभूषित्। एतत् स्मर्तव्यं, सन्निधः सनः इडागमः निषिध्यते चेदपि सन्नन्तः यः धातुरस्ति तस्य तु इडागमः अवश्यं स्यादेव। कुतः अनेकात् धातुः, निषेधस्य सम्भवो नास्ति। तस्मात् अबुभूषी, अबुभूषिष्यत् इति रूपाणि दशसु लकारेषु भवन्ति। ततः परं दीङ् धातुः इको झल् इति सूत्रं यत्र प्रवर्तते तादृशमेव उदाहरणान्तरं प्रदर्श्यते। दीङ् धातुः धातुमिच्छति इति विग्रहः, दीङ् क्षये इति धातुः। दाधातुरस्ति, दाधातुरपि धातुमिच्छति इत्येव विग्रहः, किन्तु दीङ् क्षये मीनाति विनोति दीगां लिपि च इत्येवम् आत्मं विधीयते। आत्मेऽस्ति दातुम् इत्येव रूपं भवति। परन्तु दाने दुदाय दाने इति यः धातुः तस्य दिच्छति इति रूपं भवति, इदं रूपं न। तस्मादत्र दीङ् धातुः, दीङ् धातोः अनुबन्धरूपे दी इत्यस्ति, तस्मात् सन्प्रत्ययः धातोः कर्मणः समानकर्तकात् इच्छायां वा दीसा इति स्थिते। इदानीम् अत्रापि इको झल् इत्येवम् अयं धातुः अनिटेव, अजन्ताः अजन्तत्वा ऊद्रोदन्तैर्युतिरुक्ष्णु इति कारयिका स्मर्तव्या। अयं धातुः अनिट्। तस्मात् जलादिः संलभ्यते, इडागमः भवति चेत् जलादित्वं न भवति। इदानीं जलादिः संलभ्यते, तस्मात् इको झल् इत्यनेन कित्वं भवति। कित्वं भवति चेत् गुणो नास्ति। तत्र एको विचारः, दातुमिच्छति दीसा इत्यवस्थायां मीनाति विनोति दीगान् लिपि च। यथा दातुम् इत्यत्र दीङ् धातोः तुमुन् प्रत्यये सति ईकारस्य आकारादेशः विधीयते खलु, तुमुन् प्रत्यये सति तदा दातुम् इति भवति। तद्वत् सन् प्रत्यये सत्यपि सनिमि मीनाति विनोति दीगां लिपि च इत्येवम् आत्वं भवतु, आकारादेशो भवतु इति शङ्क्यते। परन्तु तस्याः शङ्कायाः समाधानम् उक्तं भवति। अशिति एज् विषये इति अनुवर्तते। आदेश उपदेशे शिति इत्यतः एचः इति वर्तते। एज् विषये इत्येव, एचः विषये। एचः विषये इत्युक्ते दीङ् धातोः एज् विषयत्वं कदा सम्भवति इति चेत् यदा गुणो वा वृद्धिर्वा क्रियते, सार्वधातुकार्धातुकयोः परयोः सम्भवति। प्रकृते सन् यद्यपि अस्ति, गुणस्य प्राप्तिः आसीत्, गुणभावित्वम् इदानीं नास्ति। एज् विषयत्वं नाम गुणभावित्वं स्वीकर्तव्यम्। इदानीं तु इको झल् इत्यनेन सनः किद्वद्भावः उक्तः इत्यतः इति चेत् गुणनिषेधः अस्ति। तस्मात् एज् विषयत्वं नास्ति, गुणो न भवति इति कृत्वा एकारो न भवति, एकारविषयता नास्ति। तस्मात् एज् विषये एव मीनाति विनोति दीगान् लिपि च इति आत्मं प्रवर्तते। यथा धातुम् इत्यत्रैव पश्यन्तु, दी इति धातोः तुमुन् प्रत्ययः यदा भवति तदा सार्वधातुकार्धातुकयोः गुणः भवति। गुणः भवति चेत् देतुम् इति प्राप्तं खलु। यदा गुणः प्रवर्तते, गुणविषयत्वं लभ्यते, तदा एव आत्मं विधीयते, दातुम् इति रूपं भवति। प्रकृते च दीसा इत्यवस्थायां सनः कित्वम् उक्तम् इत्यतः गुणो न भवति इत्यतः एज् विषयत्वं नास्ति। अतः मीनाति विनोति दीगान् लिपि च इति सूत्रेण विधीयमानम् आत्मम् अस्य न भवति। इदानीम् अत्र न भवति, सनिवरे न भवति। एज् विषयत्वाभावात्, तदेव लिखितम्, एज् विषयत्वाभावात् मीनाति विनोति इति आत्मं न भवति। अत एव शनि मी मा इति सूत्रे मा धातोः पृथक् मीग्रहणं कृतम्।
शनि मी माघुर इति अस्ति मी मा इत्यस्ति शनि मी माघो सन्नन्ते एव इदं सूत्रं वर्तते ईशादेशविधायकं सप्तमस्य चतुर्थपादे वर्तते शनि मी माघु रभ लभ चक पथ पदाम् अच इस् इति सूत्रम् सम्पूर्णं सूत्रं नावश्यकं शनि मी मा इत्यस्ति मी मा इति मी इत्यपि इत्यस्यापि ग्रहणं मा इत्यस्यापि ग्रहणं वर्तते तर्हि उभयोर्ग्रहणं कुतः गामादाग्रहणेषु विशेषः इति अस्ति परिभाषा गामादाग्रहणेषु अविशेषः अयम् अभिप्रायः अस्ति मा इत्येव अस्तु सूत्रे मा इत्यनेन सर्वेषां मा इति रूपं यस्य वर्तते सर्वस्यापि ग्रहणं भवति मी इति धातुः यः अस्ति डुमि प्रक्षेपणे मी हिंसाय इति धातुद्वयं मी इत्यनेन गृह्यते शनैः अवगन्तव्यं मया कृष्णफलकस्य कार्यं कर्तुम् अद्य न शक्यते कृष्णफलके शनि मी माघु इत्यत्र मी इत्यनेन डुमि प्रक्षेपणे मी इति धातुः ह्रस्वान्तः ह्रस्व इकारान्तः धातुः मीन् हिंसायाम् इति दीर्घ इकारान्तः धातुः उभयोर्ग्रहणमस्ति तर्हि मी इत्यनेन उभयोर्ग्रहणं कथम् इति चेत् मी इति स्वतः दीर्घ ह्रस्वान्तः यद्यपि अस्ति तथापि शनिपरतः अज्जनगमां शनि इति दीर्घो विधीयते इत्यतः मी इत्येव भवति अतः मी इत्येवं मी मी इति द्वयोरपि धात्वोः सामान्येन ग्रहणम् तत्र इदानीं शङ्क्यते आदेश विषय मया किमुक्तं पूर्वत्र मीनाति विनोति दीगान् लिपि च इति सूत्रविषये उक्तं तच्च सूत्रं एज् विषये एव आत्मं विधत्ते इति उक्तम् एज् विषये इति न आश्रियते चेत् सामान्यतः सर्वत्र आत्मं विधीयते मीनाति विनोति दीगान् लिपि च आत्मं विधीयते इत्यतः मीनाति विनोति उभयोरपि मी मा इति पृथग्ग्रहणं नावश्यकं मी इत्यत्रापि मी मे इत्यनयोरपि मिनोति मीनाति इति एकः मी इति मिनोति इति अपरः गृह्यते उभयोरपि आत्मं निराक्रियते आत्मैर्ते मा इत्येव रूपं भवति तस्मात् मा ग्रहणेन मी मी इत्यनयोः कृतार्थयोः अपि ग्रहणं सिद्ध्यति इत्यतः मी इति पृथग्ग्रहणं न कार्यं खलु तदा शङ्केत मा इति स्वाभाविकः धातुः आकारान्तः अन्यः मा इति मी मी इत्यनयोः कृतार्थयोः कृतार्थयोः मा इति यदि ग्रहणं क्रियते तर्हि तस्य लाक्षणिकत्वं वर्तते कृतात्वस्य लाक्षणिकत्वं लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इत्येवं मा इत्यस्यैव ग्रहणं स्यात् मी मी इत्यनयोः ग्रहणं न स्यात् खलु इति चेत् तत्र उक्तं गामादाग्रहणेष्वविशेषः इति गामादा एतेषां ग्रहणे अविशेषः अविशेष इत्यस्य अयमर्थः स्वाभाविकस्य एवं लाक्षणिकस्य उभयोरपि ग्रहणम् इत्यर्थः तत् कथं ज्ञायते इति चेत् न ज्ञायते पुनरपि व्याख्यानं क्रियते दारूपाः धारूपाश्च धातवः घुसंज्ञाः स्युः दापदैपौ वर्जयित्वा इति उक्तम् दापदैपौ इति कथम् अदाप् इति वर्तते तत्र दाप् इत्यनेन कृतात्वस्यापि ग्रहणं भवतु इत्येतदर्थं दैप् शोधने इत्यत्र पकारनिर्देशः कृतः अदाप् इति प्रतिषेधः भवतु इति दैप् शोधने इति धातुः वर्तते दाप् लवने इत्यपि धातुः वर्तते इदानीम् अदाप् इत्यस्ति दाप् धातुं वर्जयित्वा
अन्ये दारूपाः दारूपाश्च धातवः भवन्ति तेषाम् उपसंज्ञा भवति इति खलु अर्थः। परन्तु दाप् इत्यनेन दैप् इत्यस्य कथं ग्रहणम् इति प्रश्ने सति आदेश उपदेशे सति इत्यनेन आत्मे कृते दाप् इति लभ्यते। दैप् इत्यत्र पकारः अत एव पठितः इत्युक्ते आदाप् इत्यत्र इति यः प्रतिषेधः सः दैप् शोधने इत्यस्यापि भवतु दैप् इत्यस्यापि उपसंज्ञा मास्तु। दैप् इत्यस्य ग्रहणं कथं दाप् इति स्वाभाविकः धातुः वर्तते तर्हि दाप्लवने इत्यस्यैव ग्रहणम् इत्यस्यैव निषेधः खलु दैप् इत्यस्य कथं निषेधः इति चेत् पकारः पकारोच्चारणमेव दैप् इत्यत्र पकारोच्चारणमेव व्यर्थं स्यात् इदानीम् अतः कृतात्वस्यापि ग्रहणं भवति दा इति विषये विशेषः नास्ति अविशेषः इत्युक्ते दैपधातोः आत्वे कृते दाप्रूपं यद्यपि सिद्ध्यति तथापि सः लाक्षणिकः दापिति तथापि तस्य ग्रहणं भवति इति सूच्यते पकारानुबन्धकरणेन भगवता पाणिनिना। तस्मात् दा इति विषये लक्षणप्रतिपत्तिपरिभाषा न प्रवर्तते इत्युक्तं भवति। एकदेशानुमत्या गा मा दा ग्रहणेषु अविशेषः इति परिभाषा ज्ञाता। एवं च प्रकृते मीमा इत्यत्र गामादाग्रहणेषु अविशेषः इत्यस्ति इत्यतः मा इत्युक्ते स्वाभाविकस्य मा इत्यस्यापि ग्रहणं मी धातोः आत्वे कृते तयोरपि ग्रहणं मा इत्यनेन ग्रहणं भवति। लक्षणप्रतिपत्तिपरिभाषा मा विषये न प्रवर्तते खलु इति शङ्का स्यात्। अतः एज् विषये तथा च किं जातम् मीमादि मी इत्यस्य पृथग्ग्रहणं न कर्तव्यम् इत्यायातं भवति। सूत्रकारेण च कृतं तदेतत् ज्ञापयति आत्मम् एज् विषये एव भवति एज् विषयत्वाभावे आत्मं न प्रवर्तते इति ज्ञायते। एवं च तदेव लिखितम् अत एव सनिमीमावु इति सूत्रे मा धातोः प्रथमं मीग्रहणं कृतम् इति। एतत् गृहीतं वा? आं महोदय हरि ओम्। बुद्धं। किमपि मया केचन अंशाः उक्ताः गृहीतम् आं महोदय अपेक्षायां सत्यां पुनरेकवारम् उच्यते। अवगतम्? अग्रे गच्छामि। प्रकृते धातुमिच्छति इत्यत्र दीधातोः आत्मन् न भवति मीनादि विनोति दीनाल्यपि च इति आत्मन् न भवति। कुतः कित्वविधानात् एज् विषयत्वं नास्ति। अतः दीश इत्यत्र संयोः इति द्वित्वे दीदीश ह्रस्वः अभ्याससंज्ञायां ह्रस्वत्वे दिदीश षत्वे दिदीश दिदीशते अत्र आत्मनेपदमेव भवति। तो हि दीर्घधातुः खलु मिथ् अनुदात्तकिल आत्मनेपदम् इत्येवम् आत्मनेपदे पदी धातुः भवति आत्मनेपदयोग्यः भवति। तस्मात् आत्मनेपदयोग्यात् धातोः सन्प्रत्ययः भवति चेत् सन्नन्तात् पुनः आत्मनेपदमेव भवति पूर्ववत् सनः इत्यस्ति। सनः प्रकृतिभूत यः धातुः आत्मनेपदं यथा आत्मनेपदी यथा भवति तद्वत् सन्नन्तादपि आत्मनेपदं भवति इत्यस्ति व्यवस्था। अतः दिदीशते इति रूपम्। दिदीशते दिदीशाञ्चक्रे दिदीशिता दिदीश्यते दिदीशताम् अदिदीशत दिदीशेत दिदीशिशिष्ट दिदीशिशिष्ट अदिदीशिष्ट अदिदीशिष्यत इति दशसलकारेषु रूपाणि भवन्ति। अनन्तरं हलन्ताच्च इति सूत्रम्।
गुहधातुर्वर्तते गुहधातुः गुः संवरणे इति धातुः अयम् ऊदित् गूहितुमिच्छति इत्यर्थे सन् प्रत्यये सति गूः स इति जाते इदानीम् इडागमस्य प्रसक्तिः सनः आर्धधातुकत्वात् इडागमः प्राप्तः आर्धधातुकस्येत् बलादेः इति इडागमः प्राप्तः नित्यमिदं बाधित्वा स्वरति सूति सूयति धूयोदितो वा अयम् ऊदित् धातुः इत्यतः पुनः विकल्पेन प्राप्तः नित्यमिदं प्रबाद्य इतः विकल्पः प्राप्तः तदा सनिग्रहगुहोश्च इति सूत्रेण पुनः निषेधः क्रियते ग्रहेः गुहेः उगन्ताच्च धातोः सनः इण् स्यात् इत्युक्तम् तस्मात् गुः धातोः वैकल्पिके इति प्राप्ते तस्य निषेधः क्रियते गुः स इत्यस्ति गुः स इति तत्र इदानीम् इकोझल् इत्यनेन किद्वत्वं न भवति गुणादिकं नास्ति परन्तु इकोझल् इत्यनेन कित्वं नास्ति कित् इति वर्तते इकोझल् इति सूत्रम् अनुवर्तते सम्पूर्णं हलन्ता इत्यस्ति हलन्ताद् इत्यत्र हलः इति पञ्चम्याः सूत्रः लुक् इति उच्यते हलः अन्तशब्दः अस्ति अन्तशब्दः हलः विशेषणं भवति अन्तः हल् इति अन्तः हल् इति हलन्त इति यद्यपि द्वेधापि व्याख्यायते लुप्तपञ्चमेकं पदमिति समासो अस्ति इति तत्त्वबोधिनीकारेण व्याख्यायते यदि समासः अस्ति तर्हि अन्त इति हलः विशेषणं विशेषणस्य पूर्वनिपातः कर्तव्यः सौत्रत्वात् परनिपातः इति समाधानम् अन्तशब्दस्य कोऽर्थः इति चेत् अत्र अन्त इति अन्तावयवः इति नार्थः अन्तशब्दस्य समीपमित्यर्थः समीपमित्यर्थः ईकः इति वर्तते इकोझल् इति ईकः अन्तः समीपः यः हल् तस्मात् परस्य इक् समीपवर्ती यः हल् तस्मात् परस्य झलादेः सनः कित्वं भवति इति पुनरपि हलन्ताच्च इत्यस्ति अन्तशब्दः समीपार्थकः हलः इति पञ्चमी विवक्षिता इकः इत्यत्र इक् समीप इक् इकः अन्ता इकः इक् वर्णानाम् अन्ता समीपात् हलः परः झलादिः सन् इति स्यात् इति सूत्रार्थः इक् समीपात् झलः परः झलादिः सन् इति स्यात् प्रकृते गूः धातु तत्र इक् इत्युक्ते ऊकारः उपधायां वर्तते ऊकारः सः इक् तत् समीपे हकारः अस्ति ततः परः झलादिः सन् इति स्यात् इति किद्वद्भावः उच्यते ततश्च संज्ञयोः इति द्वित्वम् द्वित्वे सति गुहुसा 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 मया किञ्चित् अन्यथा उक्तं गुः इति न गुः इति उपधायां दीर्घ उकारः न ह्रस्व उकारः दीर्घ उकारः इत्संज्ञा निवर्तते गुहुसा गुहुसा पूर्वोऽभ्यासः हलादिशेषः अभ्यासकार्ये कृते गुहुसा इति स्थिते
कुहोश्चुः इत्येवं चवर्गादेशः भवति। जु गोः सा ततः अभ्यासे जर्त इति जस्तं प्रकृतिजशां प्रकृतिजशः जु गुः सा इत्यस्ति। इदानीं गूढ इति ढत्वं कर्तव्यं। जु गूढ सा अस्य प्रक्रिया एकवारम् उक्ता अस्ति पूर्वं। जु गूढ सा इदानीं षडोः कस्य इत्येवं ढकारस्य ककारादेशः जु ततः पूर्वं कत्वस्य असिद्धत्वात् षडोः कस्य इति ककारादेशस्य असिद्धत्वात् एकाचो वशो भश्चषन्तस्य स्थोः इति सूत्रेण भष्भावः भवति। भष्भावे सति जु घुढ सा इदानीं षडोः कस्य इत्येवं ककारादेशः जु घुक् सा ककारात् परत्वेन सनः सकारस्य षत्वं जुघुक्षा जुघुक्षा इति रूपम् इति जातम्। इदानीं लडादये जुघुक्षति इति रूपम्। जुघुक्षाञ्चकार जुघुक्षिता जुघुक्षिष्यति इत्यादि। अनन्तरं बिभित्सति इत्यस्ति। बिभित्सति भितिर्विदारणे इति धातुः तस्मात् धातोः सन् प्रत्ययः सन् प्रत्यये सति सन् प्रत्यये सति भेद सा इत्यस्ति। अयम् अनुटि धातुः भेत्ता भेत्तारो भेत्तारः लुटि इडागमो न दृश्यते। अयम् अनुटि धातुः तस्मात् सनः इडागमो नास्ति भेद सा इत्यस्ति। इदानीं उगन्तलघुपदस्य इत्येवं गुणः प्राप्तः तदा अलन्ताच्च इति सूत्रेण कित्वं विधीयते सनः। अत्रापि इक् इकारः अस्ति। इक् समीपात् श्रूयते वा? श्रूयते महोदय। श्रूयते महोदय। भिदसा इत्यत्र इदानीं हलन्ताच्च किञ्चित् सौकर्यमस्ति इदानीम् अतः किञ्चित् 5 निमेषान् अधिकतया स्वीकरोमि। भिदसा इत्यस्ति इक् समीपात् हलः परः जलादिः सन् अस्ति सा कित्स्या किद्वद्भावः विधीयते। ततश्च भिदसा द्वित्वं भवति भिद् भिदसा भी भिदसा अभ्यासे च बी भिद् सा। इदानीं खरिच इत्यनेन दकारस्य तकारादेशो भवति बिभित्सा बिभित्सति इति रूपं तत्र भवति। बिभित्सति बिभित्साञ्चकार बिभित्सिता बिभित्सिष्यति बिभित्सतु अबिभित् अबिभित्सत् बिभित्सेत् बिभित्स्यात् अबिभित्सीत् अबिभित्सिष्यत् इति रूपाणि भवन्ति। अनन्तरं तत्र इकः इत्यस्ति। इक् समीपात् हलः परः जलादिः इति अस्ति। इकः इति किमर्थम् उच्यते चेत् तस्य प्रयोजनमस्ति यज धातुः यज देवपूजा सङ्गतिकरणदानेषु इति धातुः। तस्मात् धातोः सन् प्रत्ययः यष्टुमिच्छति इत्यर्थे सन् प्रत्ययः यज सा इत्यस्ति। अयमपि धातुः अनिट् अस्ति। जलादिः सन् लभ्यते। हलन्तः धातुः अस्ति परन्तु इक् समीपे हल् नास्ति। इक् समीपात् हलः इति वक्तव्यम्। इक् नास्ति अकारः अस्ति उपधायाम् इत्यतः अत्र कित्वं नास्ति। कित्वं नास्ति इति कित्वं भवति चेत् किं भवति वचिस्त्वपि यजादीनां किति सम्प्रसारणं स्यात्। तदिदानीं सम्प्रसारणं नास्ति कित्वाभावः। तस्मात् यज धातोः सन्नन्तस्य इदानीं सन्निगमोऽपि सूत्रेण द्वित्वं यज यज सा। पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः ततः सन्यतः इत्येवम् इकारादेशः क्रियते। अभ्यासे विद्यमानस्य अकारस्य इकारादेशः यी यज सा। इदानीं चोः कुः चवर्गस्य कवर्गः स्यात् झलि पदान्ते च झल् वर्णे परतः कुत्वं भवति। तदा यग् इति जातम्।
ततः खलि चेत् चर्त्वं ततः षत्वं यक्ष इति जातं ययक्षति ययक्षति यजति यजते उभयता अस्ति तस्मात् ययक्षति ययक्षते उभयं भवति अनन्तरं झल् किं विवर्धिषते इत्यस्ति वृधुवर्धने वृधुवृद्धौ इति धातुः वृद् तस्मात् सन् प्रत्ययः वर्धितुम् इच्छति वृद् धातोः सन् प्रत्ययः वृद् स इदानीम् अयं सेट् इति कृत्वा इडागमः जायते वृद् इस संज्ञोः इति द्वित्वं वृद् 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 इस इत्यस्ति इदानीम् उरत् पूर्वोऽभ्यास इति अभ्याससंज्ञाया उरत् इत्येवम् अकारादेशे सति वर्ध इति जातम् वर्ध वर्ध वृद् इस इत्यस्ति ततः हलादिशेषः ह्रस्वः उत्तरखण्डे वर्ध इत्यस्ति तत्र विचारः अनन्तरमुच्यते वृद्धि इत्यस्ति वृद्धि इत्यत्र पुगन्तलघुपदस्य इत्येवं गुणः भवति विवर्ध इति जातम् इसा इदानीं संज्ञतः इति उक्तं विवर्ध इस षत्वे विवर्धिष ते इति भवति मया उरत् इति उरदत्वं कृतम् अभ्यासस्य गुणः न कृतः यतोहि अत्र पूर्वं विर्वचने चेति निषेधः वर्तते खलु वित्तनिमित्ते अतिपरे अच आदेशो न स्यात् इति तस्मात् अत्र गुणः न कृतः परस्तादेव गुणः कृतः विवर्धिषते इति रूपम् अत्र को विशेषः झल् इत्यस्ति झलादिः सन् नास्ति यतोहि वृद्धधातुः सेट् इति कृत्वा सनः इडागमः कृतः इक्समीपात् झलः परः इक्समी इक् वर्तते ऋकारः इक्समीपात् झलः परः सन् अस्ति परन्तु सन् जलादिर्नास्ति अतः अत्र कित्वं नास्ति गुणः भवति विवर्धिषते इति रूपम् अन्यः एकः विचारः अस्ति श्वः बोधयिष्यामि तत्र एका परिभाषा अपि वक्तव्या अस्ति वर्णग्रहणे जातिग्रहणमिति निपात एकाजनाङ् इति सूत्रे एकग्रहणेन ज्ञापिता एषा परिभाषा तस्मात् तत्र इको झल् इत्यत्र एकः इग्राह्यो वा अथवा बहवः इकः ग्रहीतुं शक्याः वा चेत् तत्र जातिग्रहणम् इक्त्वजात्यवच्छिन्नस्य ग्रहणम् इति उच्यते एकानेकस्य वा ग्रहणम् इत्यर्थः तस्य प्रयोजनं वक्ष्यते श्वः वक्ष्यामि कोऽपि प्रश्नः शङ्का कापि शङ्का वर्तते मम पक्षतः मध्ये व्यत्ययः अभवत् अतः शृङ्गगिरौ प्रायः विद्युत् समस्या नेट्वर्क् समस्या इति बहु भवति अतः मध्ये एवं विघ्नाः आयान्ति अतः क्षन्तव्यः अहम् शङ्का अस्ति चेत् प्रष्टुम् अवसरः वर्तते नास्ति चेत् समापयामः श्वः पुनः पश्यामः मङ्गलं कर्तुं शक्यम् आम् गुरुजी तथा अस्तु धन्योऽस्मि सौत्रार्हन्ते जनैर्गुण्डैर्महर्षैर्हर्दिगं तोष्टो यजमानो त्रिगुणो विजेतेतराम्